शुद्ध्योर्ध्वगन्वामृतेदाभिरस्ता बृहस्पते परिदेयार्थेन रक्षोः मित्रागुमवादमानः प्रपञ्चं सेनाः प्रवृणो यथा जयन्नस्माक मेध्वविदार्थानां गोत्रभिदं गोविदं वज्रबाहुं जगन्तमज्म प्रवृणं तमोजसा हिमगं सजाता अनुवीरयध्वमिन्द्रगं सखायो नसगं प्रपद्मो बलविघ्नायस्तविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरोऽभ्यसत्त्वा सहोजा जैत्रविन्दरथमातिष्ठगोविदो अभिगोत्राणि सहसा गाहमानो दायो वीरश्यतमन्युरिन्द्रः दुश्चवनः प्रतनाषाढविद्योऽस्माकं सेना अवतप्रयत्सो इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः प्रयतु सोमः देवसेनानामभिवञ्जतीनां जयन्तीनां मरुतो युन्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्ध उग्रो महामनसां भुवनच्यवानां घोषो देवानां जयितापदस्थात् अस्माकमिन्द्रस्मृतेषध्वजेष्वस्माकं च इषवस्ताचयन्तो अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्धर्षयमघवन्नायुधान्युत्सत्पनां मामकानां महागुंसे रुद्रहनुवाजिनां वाजिनान्युद्रदानां जयतामेतु घोषः उपप्रेत जयता नरस्तिरावः सन्तु बाहवः इन्द्रो वशर्म यच्छत्वना दृश्या यथा सुधा अवसृष्टपरापदशरभ्ये ब्रह्मसगुंसदा गच्छामित्रान् प्रविशमैषां कञ्चनोच्युषः वर्माणि ते वर्मविश्चादयामि सोमस्वाराजामृतेनाभिवस्तां पुरोर्वरीयो वरिवस्ते अस्तु जयन्तं त्वामनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमाराविशिखा इव इन्द्रो नस्तत्र वृत्रः विश्वाः शर्म यच्छतो असुरा न जयन्तत प्रतिरथस्य प्रतिरथत्वं यद प्रतिरथ द्वितीयो होतान्वाः प्रत्येव तेन यजमानो भ्रातृव्याञ्जयत्यथ अनभिजतमेवाभिजयति सत्यं भवति दश अक्षरा विराडन्नं विराट् विराजेवान्नाद्ये प्रतिष्ठत्य सति भव अन्तरिक्षमन्तरिक्षमिवाग्नेर्धमाग्नेर्धेष्मान निधदाति सत्त्वा यद्वाभ्यां प्रतिष्ठत्यै अक्षंतल చేతికి ఇచ్చినా ओम देवीं वाचमद्रयन्त देवास्तां विश्वरूपाः पशवो वदन्ते सानो मन्त्रे शमोज्जन्तुहानाथे निर्वागस्मानुपसुष्टुरजतो अयं मुहूर्तः सुमुहूर्तो अस्तु यशिवो नाम रूपाभ्याङ्गा देवी सर्वमङ्गला तयो संस्मरणात्मं सां सर्वतो जयमङ्गलं वागीशाद्भ्या सुमनसा सर्वार्थानामुपक्रमे यन्नत्वा कृतिरुच्चास्तो तं नमामि गजाननम् अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारामूर्तये ब्रह्मणे नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव दाराफलं चन्द्रफलं तदेव विद्याफलं दैवफलं तदेव लक्ष्मीपदेन्द्रियं स्मरामि यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयोद्भूतध्रुवानी धर्मतिर्मम स्मृते सकलकल्याणभाजनं यत्र जायते पुरुषस्तमजन्नित्यं भजामि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषाममङ्गलम् येषां मृतिस्थो भगवान् मङ्गलायतनं हरिः लाभस्तेषां जयस्तेषां कृतस्तेषां पराभवः येषाम् इन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सचीपुरन्दराभ्यां नमः अरुन्धदेवशिष्टाभ्यां नमः श्री सीतारामाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो आलयदेवताभ्यो नमो नमः हस्तं प्रक्षाल्य ओम आजम्य हस्तं प्रक्षाल्य ओम केशवाय स्वाहा ओम नारायणाय स्वाहा नारायणाय नमः ओम माधवाय स्वाहा माधवाय नमः ओम गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः
प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः दोक्षजाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे नमो नमः उत्तिष्ठन्तो भूतपिशाचाः एते भूमिभारकाः अविरोधेन ब्रह्मकर्म समारभे अक्षंतराనికి వాసన ప్రాణాయామం చేయండి ఓం భో ఓం భవః ఓం స్వః ఓం మహః ఓం జనః ఓం తమః ఓం సత్యం తత్సర్వదేవం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ ఓం ఆపో జ్యోతిరసోమృతం బ్రహ్మ భూర్భువస్సువరోం అక్షంతర పుష్పం చేతికివు యజమాన స్వభాక్త సమస్త దురిదక్షయ ద్వారా శివరమేశ్వర దిష్ట శ్రీ పరమేశ్వర ప్రేత్యర్థం శుభాభ్యాం శుభే శోభనే ముహూర్తమహాజ్ఞై ప్రవర్తమానస్య బ్రహ్మాంద్రియపరార్థే శ్వేతవరాహ కల్పే వైవస్వతవన్మంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భరతవర్షే భరతఖండే మేరోర్దక్షిణదిగ్भागे శ్రీశైలస్య आग्नेय प्रदेशे कृष्णा कावेर्योर् मध्य प्रदेशे समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधौ श्री श्री शिवनाग कर्मारंभिका देवे सन्निधौ अस्मिन् वर्तमान व्यवहारिक चान्द्रमानेन स्वस्ति श्री पराभवनाम संवत्सरे उत्तरायणे वसंत ऋतौ वैशाख मासे शुक्लपक्षे पौर्णम्यायां तिथौ शुभ नक्षत्र शुभ योग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभ तिथौ श्रीमान् श्रीमतः పొలం దగ్గరికి వెళ్ళడానికి లేదా పని వచ్చేస్తాను असेतु शीताचल मध्य वासीनां तत्रापि अस्मिन् ग्रामे स्थितानाम् आगतानाम् आगमिष्यमाणानां ब्राह्मणादि स्वर्ण वर्णानां तत्ततो वर्ण श्रमोचिता कर्मानुष्ठानद्वारा जनिता चित्तशुद्धि संपादिता साधना चतुष्टया समासादिता आत्मविचारणा संजाता प्रत्यतो हैंदव संधाना निष्ठा निरास्ता शेषानर्था व्रातता संबोधिता अखंड आनंद ब्रह्म साक्षात्कार सिद्ध्यर्थो अस्मिन् ग्रामे निवासितानां ब्राह्मणानां वेद वेदांगादि समस्त विद्या ध्ययन तत्ततो मंत्रानुष्ठान जप होमार्चना अभिषेक संध्योपासना अग्निहोत्र यज्ञयागादि सत्क्रिया फल सिद्ध्यर्थो गुरुदेव भक्ति परायणानां निर्विघ्न तत्ततो अर्चना फल सिद्ध्यर्थो अस्मिन् देशे अस्मिन् ग्रामे क्षामा धाम्बरा महामारी प्रवेश अग्निभय जारभय चोरभय समस्त पीडा परिहारार्थो गवामपि वत्स रक्षण अनंतर परिमित तादि क्षीर प्रधानेन समस्त जन संतोषण करणार्थो तपस्वी जनानां पंचेन्द्रिय विजय सिद्ध्यर्थो सत्कुल नारीणां स्वपति देवता तात्पर्य फल सिद्ध्यर्थो प्रजा प्रभुत्वांग प्रधान हस्तश्व रथ पदादित्यादि
विविध ऐश्वर्य फल सिद्ध्यर्थं वैश्यानां तत्ततो कर्माचरण कृषि गोरक्षक शिध वाणिज्याभिवृद्ध्यर्थं विवाहित सत्कर्म अनुष्ठान योग्यता सिद्ध्यर्थं देव ब्राह्मण साधु सज्जन सेवा समासादिता धार्मिक बुद्धि धनधान्य समृद्धि द्वारा तत्ततो उद्योग धर्म कार्याचरण संरक्षणादि यागादि सिद्ध्यर्थं सत्कर्म अनुष्ठान योग्यता सिद्ध्यर्थं सर्व स्त्री पुरुष जनानाम् आश्रिता सत्य याग क्रिया कर्म समा योग्यता सिद्ध्यर्थं ग्रहादि उपद्रव उपघात शत्रुवर्ष वाततापादि प्रयोग उपद्रव नाशनार्थं कालसर्पादि दोषजनिता जनिष्यमाण सर्व उपद्रव सर्व दोष परिहारार्थं निजाकुल चार अनुष्ठान तात्पर्य पुत्र मित्र कलत्र भ्रातृ बंधु दास दासी जना सहितानां विमल विज्ञान संपन्न नानाविध सौख्य अनुभव सिद्ध्यर्थं आद्यजित तात्पर्य षण्मुख शत्रुभिः राक्रमित भारत भूभाग